एतद्वै सत्यकाम परं चापरं ब्रह्म यत्तदोङ्कारस्तम् अवित्तस्माद् विद्वान् एतेन एव आयतनेन एकतरं मन्वेति इति तत्प्रतिवचनम् उपक्रम्य स यदि एकमात्रमविध्यायेत तेन संवेदितस्तूर्णमेव जगत्यापि सम्पद्यते। एकमात्रेण प्रणवस्य ध्यानस्य अपरं फलं, द्वितीयमात्रेण अपरं फलं, तृतीयेन अपरं फलम्। एवं मनुष्यलोकम् उपनयते अकारमात्र ध्यानेन। क्वचिदस्य अर्थान्तर ऊहे ऋग्भिरेनम् इति उक्त्या अकार ऋग्वेदस्यात् उकारस्साम उकारः यजुः उच्यते मकारः सामवेदस्य अकार उकार मकार मकारेषु ऋग्यजुस्साम बुद्धिं कृत्वा यदि तेन अकारादिभ्यः एकमात्रेण ध्यायति तत्र एकमात्रेण नाम एक प्रथममात्रेणैव ध्यायते तेन ऋग्भिरेदम् इति वचनात् मनुष्यलोकं सम्पद्यते। अर्थात मनुष्यलोकम् उपनयन्ते स तत्र तपसा ब्रह्मचर्येण श्रद्धया संपन्नो महिमानम् अनुभवति इति। मनुष्यलोकं सम्पद्य तत्र मनुष्यलोके सर्वाधिकं किं कार्यं तपश्रद्धा तपया श्रद्धया तपश्रद्धेयि उपवसत्यरण्ये शान्ता विद्वांसः भैक्षचर्यं चरन्ताः तेषामसो विरजो ब्रह्मलोको नयेषु जिह्ममनृतं न माया। एवं छान्दोग्यश्रुत्या प्रथममात्रे मात्रं ध्यायमानः तदनन्तरं मन्ये अस्य भवति क्वचित् तु उत्क्रमणानन्तरं प्रथममात्रां ध्यायति। प्रथममात्रया ध्यायमानः उत्क्रम्य मनुष्यलोकं सम्पद्यते। क्वचित् अकारत्वात् अकारमात्रस्य ध्यानमेव मनुष्यलोकस्य प्राप्तिः। मनुष्यलोकं सम्प्राप्य स तु श्रद्धा किं भवति तपसा ब्रह्मचर्येण श्रद्धया सम्पन्नो महिमानम् अनुभवति। कः यः एकमात्रेण प्रणवेन ध्यायति। द्विमात्रेण मनसि सम्पद्यते योऽन्तरिक्षं यजुर्भिरुन्नीयते सोमलोकं स सोमलोकं सोमलोके विभूतिम् अनुभूय। यत्र किञ्चित् व्यत्यासः वर्तते यजुर्भिरन्तरिक्षम् अंतरिक्षम यजुर्भिर्नीयते और मकारेण सोमलोकम सोमलोकम सोमलोके विभूति अनुभूय पुनरावर्तते। तिस्रो मात्रा मृत्युमत्या प्रयुक्ता अर्थात त्रिभिः एकया द्वितीयया तृतीयया ध्यायमानः पुनरावर्तते। इति एकमात्रम् ओंकारम् उपासीनस्य तत् प्रथममात्रात्मक ऋक्प्रापणीयं मनुष्यलोक प्राप्तिफलम् हिमात्रं तमुपासीनस्य तद्वितीयमात्रात्मक यजुः प्रापणीय अंतरिक्षलोक प्राप्तिफलं च अभिधाय इदमाम्नायते यः पुनरेतं तत्र ध्यातव्यः परमपुरुष एव ईक्षणीयः फलफलिनोर ईक्षणध्यानयोः एकविषयत्व नियमात्। परम पुरुषमित्यत्र परत्वावधित्वेन विवक्षितस्यापि केभ्यश्चित् परत्वसंभवेन परात् परं पुरुषयं पुरुषं विधि निर्देशस्य ततो भेदावहत्वाभावात् भेद आवहत्वाभावात् भेदावहत्वं तत्र न भवति। अतएव परात् परं पुरुषयं पुरुषम् इति निर्देशस्य इति स्थिते यो ध्यातुः निरीक्षण विषयः पुरुषः तत्र तेधा संशयं दर्श अत्र इति। अन्यो वा इत्यनेन हिरण्यगर्भो नारायणो वा इति कोटिद्वयं संगृहीतम्। शोभनं स्पष्टं भवति भविजी। अन्यो वा इत्यत्र हिरण्यगर्भो नारायणो वा इति कोटिद्वयम् अपि संगृहीतम्। तो अन्यः अस्मिन् संदेहवाक्ये अत्र संदेह अत्र इत्यनेन परमेश्वर इति कोटिबीजं सूचितम्। यस्योपक्रमे एतद् वै सत्यकाम इत्यादिना परब्रह्मणः परमेश्वरस्य उपासना विधित्सावगत्य विधित्सा ये यः विधित्सा आसीत् विधातुम् इच्छा विदधातुम् इच्छा वा रामसलय्य आगता सम्पूर्णमन्ते स्वान्त विधातुम् इच्छा स्वान्त विधातु
विदिथित्सा विदित्सा अवगताउ इत्यर्थः। परमेश्वरस्य उपासना विदित्साउ अपगता। विदित्सा अवगताउ ईक्षतिकर्मत्वेन श्रूयमाण इत्यनेन तदन्यो वा इति कोटिर्बीजं सूचितम्। तदन्यः इति अनेन हिरण्यगर्भः नारायणः इति कोटिद्वयं सूचितम्। पूर्वत्र हि अदृष्टं दृष्टि इत्यादिना परमेश्वरस्य प्रत्यक्ष विषयत्वम् उक्तम्। अथ ईक्षितिकर्मत्वश्रवणं परमेश्वरादन्यत्रैव सम्भवति इति भावः। नासौ परमेश्वरः तत्र पूर्वपक्षेण यदि तत्र इदानीम् अग्रे व्यावर्तयिष्यतः पूर्वमेव तत्र न्यस्तं परमेश्वरः न इति अस्य प्रतिज्ञा पूर्वपक्षस्य प्रतिज्ञा। ईक्षतिकर्मत्वश्रवणादेव इति भावः। ईक्षतिकर्मत्वश्रवणं परमेश्वरस्य न सिद्ध्यत कर्मणा श्रवणात् ईक्षतिकर्मत्वश्रवणात् ईक्षति कर्मत्व ईक्षति कर्मस्य कर्तृत्वं परमेश्वरस्य न भवति, परमेश्वरात् अन्यैव सम्भवति। तत्र अदृष्टं दृष्टि अदृष्टा किम् अश्रुता श्रुतः अमतः अमनः मन्तः मन्त्री इत्यादिभिः तत्तत् परमेश्वर विषये न सुसंगतम्, अतएव न परमेश्वरः इति पूर्वपक्षः। तस्तर्हि इति आकांक्षायां यदि परमेश्वरः नास्ति कः? हिरण्यगर्भः। तत्प्राप्तिश्रवणात् मूले हिरण्यगर्भलोक हिरण्यगर्भ इति श्रुतिसम्मतम्। अत्र कार्य ब्रह्मलोकपर इति भावः। हिरण्यगर्भ कार्यब्रह्म एव भवति। ननु हिरण्यगर्भे जीवघनात् परात् परम् इत्येतद् अनुपपन्नम्। यदि हिरण्यगर्भः जीवघनात् परात् परं पुरुषम् उपैति तत्र परात् परं जीवघनात् हिरण्यगर्भः जीवघनात् परात् परः इति उक्त्या तत्र हिरण्यगर्भः जीवसंघातवाची हि जीवघनशब्दः घनाः कठिनसंघातम् एक काठिन्यमुद्गरा इत्यभिधानकोशात् अमृतेषु घनशब्दार्थेषु संघातस्येव योग्यत्वात् एवं च अत्र यदि जीवघनः जीवसमष्टिरूपो हिरण्यगर्भः तदा तस्यैव तस्मात् परत्वम् अनुपपन्नम्। हेतुः स्पष्टं भवति भोवीजी। हिरण्यगर्भः जीवसंघात इत्यस्य संघातः भवति हिरण्यगर्भे जीवघनात् परात् परम् इत्येतद् हिरण्यगर्भे अनुपपन्नम्। यतो हि जीवशब्दः संघातवाची भवति जीवघनः और जीवघनाः कठिनसंघातं काठिन्यमुद्गरा इत्यादि वचनात् संघातस्य एव अत्र अन्वयः भवितुं योग्यः। एवं चात्र यदि जीवघनः जीवसमष्टिरूपो हिरण्यगर्भः तदा तस्यैव तस्मात् परत्वम् अनुपपन्नम्। जीवसमष्टिरूपो हिरण्यगर्भः इत्यपि केषाञ्चित् मते भवति जीवसमष्टिरूपः, किन्तु तत्र जीवसमष्टिरूपे हिरण्यगर्भे किं भवति सर्वेषामेव तत्र जीवेषु किं सादृश्यं तत्र न स्यात् जीवानां। अतः अस्य एकजीववाद प्रक्रियया एव सम्यक् समाधानं
जीवसमूह इति तत्र नारायणे अपि जीवसमूहः आपो नारा इति प्रोक्ता नरो वै नरसूनवः इति मंत्र इति वचनात् नरसमूह जीवस्यापि नानात्वं भवत्येव। जीव जीवसमूहः तथापि समूहान्तर्गतस्य तस्मात् परात् परत्वम् अनुपपन्नं जीवात् परात् परं किमपि न भवति, अर्थात् जीवात् परात् परत्वं हिरण्यगर्भस्य न उपपन्नं। यदि व्यष्टिसमूह एव तर्हि तस्मात् यः परः ततः परत्वम् इति हिरण्यगर्भस्य अनुपपन्नम् इत्याशङ्क्याः परशब्दस्य जीवघनात् परः पुरुषयः जीवघनात् परः जीवघनो अत्र जीवसमूह नेतस्मादति विशेष्यमाणः परिदृश्यमानो व्यष्टिसमूह एव भवति। पंचम्यौ समानाधिकरणे घनात् जीवघनात् और पुरुषयात् न पुरुषयात् न जीवघनात् उपरि किमासीत् परशब्दस्य परात् परं मित्र परात् परः इत्यत्रापि पंचमी समानाधिकरणे वर्तते। तथा च प्रकृत्यादिभ्यः पराव्यष्टिजीवपरात् जीववर्गात् परा मुख्यजीवेऽपि हिरण्यगर्भे संभवति न किंचिद अत्र अनुपपन्नम् इत्याशयः। हिरण्यगर्भः मुख्य एक जीववाद पक्षे अन्येषां चिदाभासत्वे तो चिदाभासानां समूहः नाना जलबुद्बुदवत् इति वदति क्व वेदश्रुतिः। वेदस्तुत्यां जलबुद्बुदवत् यथा जलं बुद्बुदाकारः तत्र किं भवति जलवायुः इत्यादि संयोगेन बुद्बुदायमानाः भवन्ति। बुद्बुदानाम् असंख्याकत्वात् तो तत्र केवलं जलसामान्यात् बुद्बुदानां पृथक्सत्ता न भवति, आभासमात्रमेव भवति। एवं जीवानामपि आभासमात्रत्वं यद्वा जीवाभासः चिदाभासः वा चिदाभास इति पक्षे अन्ये चिदाभासां नानात्वे वा एकत्वे वा नास्ति आग्रह। मुख्य एक जीवः हिरण्यगर्भे तत्संभवति न किंचिदत्र अनुपपन्नं वित्याशयः। यतो हि हिरण्यगर्भः तत्र जीवघनात् पराद् हिरण्यगर्भात् परत्वः इति मूलश्रुतिः ब्रवीति। तो हिरण्यगर्भ इति पक्षः यद् भवता व्याव्रियते तद् कथं पुरुषशब्दवाच्यत्वाद् यथा शङ्करशब्दो अयं महादेवे अवतिष्ठते तथा पुरुषशब्दोऽपि वासुदेवे अवतिष्ठत इत्यादि पुरुषशब्दस्य असाधारणीयेन नारायणे शक्ति स्मरणाद इति भावः। जीवघनात् पराद हिरण्यगर्भात् इति तो जीवघनात् परात् हिरण्यगर्भात् इति अत्र सप्तमी यदि पंचमी अत्र समानाधिकरणे स्यात् तो जीवघनो व्यष्टिजीववर्गः अत्र व्यधिकरणे पंचम्यौ हिरण्यगर्भात् इत्यस्मिन् व्यधिकरणं जीवघनात् इत्यस्मिन् जीवघनात् परात् अस्मिन् अपि व्यधिकरणम्। यदि समष्टिजीवः तदा समानाधिकरणे भवति उभयथापि हिरण्यगर्भपरत्वं वाक्यार्थ इति स नारायणे समुपद्यत इति भावः। समानाधिकरणे नारायणे उपद्यत किंतु अत्र पंचमी व्यधिकरणे जीवगणे और हिरण्यगर्भे जीवघनात् हिरण्यगर्भात् वाक्यार्थं स नारायणे समुपद्यत इति भावः। प्रणववाच्यत्व प्रसिद्धेः तृतीयः हेतुः Probablemente Samicha. प्रणववाच्य प्रणववाच्यत्व प्रसिद्धेरिति प्रपंचसारादिषु शेषः प्रत्यभिज्ञानात् च अयमाशयः यत्तत्कवयो वेदयन्त इत्यत्र तद्विष्णोरिति मंत्र श्रुति विष्णुपद साधारण विद्वद अनुभवत्व विषयत्व प्रत्यभिज्ञानादिह
ब्रह्मलोको विष्णुपदमेव इति तत्र ईक्षणविषयः तदर्थं ध्यातव्यस्य पुरुषो विष्णुरेव। न चैवं सति परब्रह्मोपासना विदित्सया उपक्रम्य कश्चिद्विरोधः। अस्मिन्नेव श्लोके तमोङ्कारेण अन्वेति इति ओङ्कारेण विष्णुपासनया तत्प्राप्तिम् अविधाय तत् यत्तत् शान्तम् इत्यादिना ओङ्कारेणैव शान्तत्वादिविशिष्टं शिवं प्राप्नोति। वचनात् ओङ्कारेण शिवोपासनस्यापि विधिसिद्धेः। एवं च शान्तत्वादि ब्रह्मलिङ्गैः उपसंहारस्यापि विरोधः उपक्रमोपसंहारविरोधः अत्र न वर्तते। प्रत्युत सिद्धान्तिन एव उपक्रमोपसंहारविरोधः। एतावता पूर्वपक्षः। उपक्रमे परब्रह्मोपासनावत् परब्रह्मोपासनापि अपरब्रह्मोपासनापि तल्लोकप्राप्तिफल उपक्षिप्ताः। न च यः पुनरेतम् इत्यादेः परब्रह्मोपासना विषये। तत्र परब्रह्मोपासना त्रिमात्रेण ओङ्कारेण विध्यायीत अत्र परब्रह्मोपासना एकैकेन मात्रया प्रथममात्रया द्वितीयया तृतीयया तत्र भवति। तत्र किं भवति अपरब्रह्मोपासना। तो तत्तद् लोकप्राप्तिफल उपक्षिप्ता न च यः पुनरेतम् इत्यादेः परब्रह्मोपासना विषये ततो अन्यत्र कश्चित् अपरब्रह्मोपासना विधानं कृतम् इति प्रदर्शयितुं शक्यम्। ये प्राप्तिफलोपर इति एवं उपक्रमोपसंहार विरोधः सिद्धान्तिनः पक्षे आगच्छति और येन अत्र प्रत्याक्षिप्तं यदि कदाचित् उपक्रमोपसंहार विरोधः शान्तत्वादि ब्रह्मलिङ्गैः उपसंहारस्यापि विरोधः अस्माकं पक्षे यः विष्णुपासनापरः येन अर्थः कृतं येन वा हिरण्यगर्भोपासनापरः हिरण्यगर्भपरः अर्थः कृतम् उभयोः अविपक्षे उपक्रमोपसंहार विरोधः नैव याति इति पूर्वपक्षः। न च यः पुनरेतम् इत्यादि परब्रह्मोपासना विषयत्वे ततो अन्यत्र क्वचिद् परब्रह्मोपासना विधानं कृतम् इति प्रदर्शयितुं शक्यम्। न च औपसंहारिकश्लोकस्य प्रागुक्तोपासना फलोपसंहारमाकृत्य यत्तत् शान्तमजरममृतमभयं परं चेति प्राप्यानन्तरं समुच्चयार्थश्चकारो युज्यते तस्मात् शान्तत्वादिविशिष्ट एव परमेश्वरः। ये प्रणवार्थः पुरा यद्प्रोक्तं तत्र प्रणवार्थः शिवेपि युज्यते। तत्र परब्रह्मोपासना अत्र शिवः नाम किं त्रिदेवान्तर्गतः शिवः त्रिमूर्त्यन्तर्वर्ती शिवः अत्र विप्रेयते। तस्मात् शान्तत्वादि विशिष्ट एव परमेश्वरः ईक्षति विषयस्तु तदन्यश्चतुर्मुखो नारायणो वाहिति। सूत्रे सा इति निर्देशो यस्य परमेश्वरस्य उपासनम् एतत् वै सत्यकामो परञ्च इत्युपक्रम विधित्सया उक्तं स एव ध्यानेक्षणवाक्ययोः परशब्देन प्रत्यभिज्ञाप्यता इति सूचनाय इत्यभिप्रेत्याह ईक्षति विषयस्य परमेश्वर इति। न च ईक्षणवाक्ये परात्परम् इति निर्देशस्य अस्ति उपक्रमगत परब्रह्म प्रतिभिज्ञा इति वाच्यम्। तत्र ईक्षति विषयः स परमेश्वर एव। तत्र ईक्षणवाक्ये परात्परम् इति निर्देशात् तत्र परब्रह्म प्रतिभिज्ञा न भवति इति न वाच्यम्। कथं न वाच्यम् अग्रे वक्ष्यति। परं च ब्रह्म इत्युपक्रमे अवरब्रह्मणः सन्निहितनिर्दिष्टितया तस्यैव परभावाक्षेपित तत्प्रतियोगिताया अन्वयात् ईक्षणवाक्ये अपि तस्मात् परब्रह्मण एव ईक्षति कर्मणः परत्वप्रतिपादनात् ईक्षणवाक्ये तस्मात् अपरब्रह्मण एव ईक्षति कर्म परत्वप्रतिपादनात्। परब्रह्मण ईक्षतं न भवति। तत्र शून्यस ईक्षत लोकानुसृजा इति तत्र अपर कारणब्रह्मणः
कारण ब्रह्मणि ईक्षा भवति परब्रह्मणः ईक्षित्वादि ईक्षितकर्मादि दीनीन् परब्रह्मणि न भवन्ति अत्र उच्यते ननु परब्रह्म परशब्द प्रत्यभिज्ञानुसारेण परब्रह्मोपासनया सह विधित्सिततया उपक्रान्ता क्वचिद अपि अपरब्रह्मोपासना न विहिता स्यात् इति चेत् मा भूत् क्वचिदपि अपरब्रह्मोपासना न विहिता परब्रह्म परशब्द इत्यभिज्ञानुसारेण पर इत्यनेन उत्कृष्टत्वं सूच्यते तो अपरब्रह्मणः एव इच्छति कर्म प्रतिपादन परब्रह्मोपासनया सह विधित्सित तयोपक्रांता परब्रह्म उपासना तत्र अ, अ, शब्द कार्य ब्रह्म शब्द ब्रह्म परब्रह्म इत्यादि तारतम्येन परब्रह्मोपासनया सह विधित्सततया उपक्रान्तः कश्चिदपि अपरब्रह्मोपासना न विहिता तत्र विधित्सिततया क्वचिदपि अपरब्रह्मोपासना न विहिता इति मा भूत् परब्रह्मोपासनायाः क्वचित् विधानं वरं न स्यात् सर्वस्यापि अस्य प्रकरणस्य त्रिमात्रोऽङ्कार परब्रह्मोपासना विधि अर्थत्वात् तो अत्र अपरब्रह्म इति पक्षे अकारेण केवलं मनुष्यलोकम् एव ऋग्वेदं विदुर्विरन्तरिक्षितं सामवीर्यत्तत् कवये वेदयन्ति तो येभ्यः अकार उकार मकारेभ्यः भूलोक अंतरिक्षलोक और किमासीत् सामवीर्य तत् कवय वेद अर्थात् द्युलोक स्वर्गादि लोकानाम् एव प्राप्तिर्भवति परब्रह्मणः प्राप्तिः तु अततिमात्रेण ओङ्कारेण विध्यायित इत्यनेनैव भवति तत्र ये त्रिमात्रेण ओङ्कारेण आत्मानं तत्र आत्मनः तेन चित्तसमाधानं मोक्षुणां विहते किमात्र ओङ्कारेण ये तत्र न शक्नुवन्ति तेषाम् अकार उकार अकार इति एकैकस्य मात्रायाः तत्तत् लोकवासनानुसारेणैव तस्य फलम् उक्तम् तस्माद् एवं भूत महिमशालिना ओङ्कारेण मात्रा त्रैगुण्यरहितेन वैगुण्यरहितेन हेयम् अल्पक अल्पफलमपरं ब्रह्म विहाय परम एव ब्रह्मोपासनीयम् अत्र प्रणवादिषु अपि निर्विण्णानां प्रणिहित बृहद एषणा त्रितयवताम् एव अधिकाराः वर्तन्ते यैः लोकेशणा प्रणिहिता शब्दं वर्तते रामस्लाई निर्गतः किम् सम्पदी सम्पद अत्र निहिता संसत् सन्ति प्रणीत बृहदेशणा त्रितयवताम् एव अत्र अधिकारः येषां निहित इति मूलवाक्यं तदादिति स्वर्गबलातरत्वमिति जी तो एवं हेयरूपकम् अल्पफलं परं ब्रह्म विहाय परमेव ब्रह्मोपासनीयम् परब्रह्मोपास्ति परो यं त्रिमात्रेण विध्यायित इति विधानं वर्तते तत्र क्वापि ये ऋग्भिरेतं तत्र भूलोकमात्रे एव पर्यवसेयम् और अंतरिक्षमात्रे पर्यवसेयम् और स्वर्गमात्रे पर्यवसेयम् इति न क्वापि प्रशस्तम् तो तस्य फलं विहाय अल्पफलम् अपरं ब्रह्माणं ब्रह्म विहाय परमेव ब्रह्मोपासनीयम् एवं एकवाक्यत्वसंभवे वाक्यभेदकल्पना अयोगात् तत्र एकस्मिन्नेव वाक्ये तत्र अपरब्रह्मणः अपि तत्र विधित्सा नास्ति अपरब्रह्मणः उपास्तेर अनन्तरम् अपि अपरब्रह्मणि अत्र अवलोकितं मुक्तं परब्रह्मणि ऋग्वे तव श्रद्धा ब्रह्मचर्येण ये एकमात्रेण ओङ्कारेण एकमात्रेण यो विध्यायते तस्य केवलम् ऐहिकम् एव फलं भवति अस्मिन् लोके मनुष्यलोकेऽपि स तपः ब्रह्मचर्यादीन् अनुष्ठाय तदनन्तरं लोकेभ्यः निर्विण्णः सन् सञ्जातनित्यानित्यवस्तुविवेकः सन् स्वात्मानं प्रणवेन अभिध्यायते तो तत्र पौर्वापर्यम् अपि कैश्चित्
स्वीकृतं, किन्तु ये शब्दब्रह्मणि निष्णातः परब्रह्मादिगच्छति। शब्दब्रह्मफलं यः न इच्छति, सर्वशब्दब्रह्मफलं भवति शास्त्रेषु व्याप्तिः, शास्त्रार्थे व्याप्तिः, ये नादानुसंधानेन उत्तर ब्रह्मलोकादि फलानां प्राप्तिः, तो तत्र ये निर्विण्णाः ते साक्षात् त्रिमात्रेण ओंकारेण अभिध्यायीत इति वचनात् परमैव ब्रह्म उपासनीयम्। एकवाक्यत्व अस्मिन् एकवाक्यत्वं सिद्ध्यति, वाक्यभेदकल्पना अत्र न जायते। तस्माद् एकवाक्यता साकांक्ष परब्रह्मकरणानुगृहीत परश्रुति प्रत्यभिज्ञा बलात् ईक्षित विषय ईक्षितव्य ईक्षित इति विषयः स परमेश्वर, ईक्षति कर्म विषयः स परमेश्वरः अत्र उत्तरतमोंकारेणैव आयतनेन अन्वेति। विद्वान् तत् शान्तम् अजरम् अमृतम् अभयं परं चेति तदसाधारण शान्तत्वादि धर्म व्यपदेशात् तमोंकारेणैव आयतनेन अन्वेति विद्वान् तं यत् शान्तम् अजरम् अमृतम् अभयं परं चेत्। तो अत्र परब्रह्मण एव अत्र व्यपदेशः, असाधारण शान्तत्वादि धर्म व्यपदेशः। न हि हिरण्यगर्भे तत्कार्ये शान्तत्वादिकम् अस्ति। ब्रह्मलोकम् इति परब्रह्मणः शिवस्य लोकः प्राप्यतया अवगम्यते। ये शिवस्य परब्रह्मत्वं अनेन श्रीकण्ठाचार्येण पुरा साधितं। तत्र तस्य उपोद्बलकत्वेन ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् इति श्रुतिः तत्र उदाहरकं वर्तते। शिवस्य लोकः प्राप्यतया अवगम्यते। जीवघन इति जीवसमष्टिरूपो हिरण्यगर्भः तस्मात् परात् परं हि ध्येयं श्रूयते। परात् परम ही ध्येयम तस्मात् हिरण्यगर्भात् परः, और यत् परात् परम ही ध्येयम श्रूयते तदो हिरण्यगर्भ पक्षो न युक्तः नारायण इति यदुक्तं पुराणादिषु हिरण्यगर्भोपासका असुरादयः भवन्ति। पुराणे हिरण्यगर्भ उपासनया सर्वेपि ये असुराः मधुकैटव महिषासुराः शुम्भनिशुम्भौ सर्वे अधीव बलवांसः वृत्रासुराः सर्वे ब्रह्मणा प्राप्तवराः कथनं कुर्वन्ति। तदैव हिरण्यगर्भ उपास्तिः अपि तत्र बहु न प्रशस्तं, किन्तु हिरण्यगर्भात् अपि परात् परं यः नारायणः इति यदुक्तं तद्विचार्यतां। नारायण इति कुतस्मादागतः? विश्वरूपत्वात् नारायणस्य विष्णोर्वा विशरीरी व्यापी अर्थगत्या एव विष्णोर्सर्वव्यापकत्वं भवति। अतएव न हिरण्यगर्भः किन्तु विष्णुरेव इति कथं प्राप्यते? तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः। तो विष्णुं कथं न पश्य? यत्र विचार्यं क्यों ये रामचंद्र महाभागा तद्विष्णोः परमं पदं इत्यस्य ये अप्पय्य दीक्षितेन अतीव विलक्षणः अर्थः अस्ति। तो विलक्षणं संबंधे षष्ठी आचार्य तर्हि विष्णोः यथा रामस्य पुस्तकं तर्हि रामसम्बन्धयुक्तं पुस्तकं विष्णोः परं पदविधि सम्बन्धे गृहीतेनैव तत्र परमेश्वरः तत्र अभिव्यज्यते। अतः यथा भवद्भिरेव उक्तं विष्णुः यं ध्यायति तदेव परमं पदम् इत्येव तत्र अत्यन्तं समीचीनं। तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः। विष्णुश्च ये धाम्ना स्वेन सदा निरस्तकुहकः यः यद्विष्णोः परमधामम् एवं तत् अंतर्मुखतया विष्णुः स्व शिवस्वरूपे निमग्नः भवति। सत्यं यज्जीवगणात् हिरण्यगर्भादपि पराद् उत्कृष्टात् नारायणात् परमुत्कृष्टं पुरीशयानम् अन्तर्यामि तया अत एव पुरुषं परं ब्रह्म तदुपासकः साक्षात् पश्यति सत्यमाचार्य सत्यम् इति वर्णितम्। एवं। तो इदानीं ये ऋक् परिशिष्टे वर्तते, किन्तु एभ्यः ऋक् परिशिष्टीयाः ऋक् परिशिष्टे वर्तते कृष्णयजुर्वेदे इति वर्तते। ये नारायणीयम् इति नामधेयः
ये वैष्णवानां मन्दिरादौ तत्र अभिषेका अवसरे अस्य पारायणं क्रियते किन्तु आचार्य तत्र राहो शिरा इव उपचारे षष्ठी वक्तुं शक्यते किं वक्तव्यं यदि तत्र वेदे असति सति वेदे क्वचित् सन्ध्यादि अवसरः स्यात् विष्णुरेव शिवः शिव एव विष्णुः सत्य तो तत्र यदि भेद एव नास्ति तर्हि तु तयोरैक्यं तत् केवलं ये भेदाग्रह गृहीताः सन्ति स्थूलेक्षिकया शास्त्राणि शास्त्रार्थम् अन्विष्यमाणाः तेषां परितोषाय दुर्जनपरितोषाय एवम् उक्तं तज्जनानां कृते तु नास्ति एव भेदः विष्णोस्तु हृदये शिवः शिवस्य हृदये विष्णोस्तु हृदये शिवः तदुपासकात् पश्यति वर्णितं भरतं सत्यं परं ब्रह्म पुरुषं कृष्णपीडं परमेश्वर एव इति भावः व्यपदेशादिति सौत्रं हेतुं व्याचष्टे उत्तरत्र शान्तत्वादि कृतज्ञान ईक्षणकर्म कर्मणो अन्यत्र उपासनान्तरविषये अन्वेति वक्तुम् अयुक्तम् अत्र शान्तत्वादिधर्मात् कृतध्यान ईक्षण कर्मणोः अन्यत्र उपासनान्तरविषयः अर्थात अपरब्रह्मणः उपासनया तदनन्तरं परब्रह्मणः उपासना विधित्सितम् इति वक्तुम् अयुक्तम् वाक्यभेद प्रसंगेन अत्र उपासनांतर विधि अनंगीकारात् तत्र वाक्यम् आहत्य सौत्रार्थम् अस्मिन् विषये न पर्यवस्यति सौत्रार्थे तु एकस्यैव ब्रह्मणः उपासना विधीयते अमृतमभयं परं चेति चकारस्य ईक्षति कर्मणि एव शान्तत्वादि गुणसमुच्चयार्थत्वोपपत्तेः इति भावः न हिरण्यगर्भः तत्र हिरण्यगर्भे शान्तत्वादीनां भावः प्रसिद्धं सर्वत्र तु नारायणे शान्तत्वं भवति शान्ताकारं भुजगशयनम् इति लोके बहु प्रसिद्धं वर्तते क्यों जी बहु भट्ट जी हिरण्यगर्भः तु शान्तः नास्ति किन्तु नारायणे शान्तिः वर्तते शान्ताकारं भुजगशयनं सर्वेभ्यः ज्ञायते शान्तत्वात् शान्तरत्व अजरत्व संभवेपि अमृता अभय परशब्दोक्तानि नित्यमुक्तत्व संसार मोचकत्व विषयाधिकत्वानि न उपपद्यन्त शान्तत्वे न का विवादः शान्तम् और तो अजरत्वे विवादः नास्ति किन्तु अमृत अभय परः शब्दः नित्यमुक्तत्व संसार मोचकत्व विश्वाधिकत्वानि न उपपद्यन्ते क्व नारायण विष्णु नारायण पक्ष नित्य मुक्त अस्माकं अद्वैत सिद्धि मदेवी एवमेव मोक्ष प्राप्त इव स्वयं विजयते तत्र मोक्षा पुराबद्धः तदनन्तरं मुक्तः इति प्रसङ्गः नास्ति इवकारेण नित्यमुक्तत्व संचारमोचकत्व विश्वाधिकत्वादीनि तत्र नौपपद्यन्त इत्याह अमृतमभयम् नित्यमुक्तत्वं ये न नित्यमेव सांसारिक सकलदोष निर्मुक्तत्वम् नित्यमेव सांसारिक सकलदोष नित्य निर्मुक्तत्वं शान्तविशेषणेन तल्लाभात् नित्यमेव नित्यमुक्त इति उक्ते तत्र शान्त इत्यनेन नित्यमुक्तः न हि बद्धः कदाचित् शान्तः उपलभ्यते तो ब्रह्मणः परब्रह्मणः मोक्ष प्राप्त इव स्वयं विजयति विष्णुर्विकल्पादिको या सविकल्पः सन्नपि तस्य बन्धकल्पना विष्णुर्न भवति अतएव इवकारेण पुराबद्धः आसीत् बद्धवत् प्रतीतम् इदानीं मुक्तवत् भाव्यते इत्याह अमृतमभयं नित्यमुक्तत्वं विह न नित्यमेव सांसारिक सकलदोष निर्मुक्तत्वम् शान्तविशेषणेनैव तत् प्राप्यते सांसारिक सकलदोषमुक्तत्वं तत्र शान्त इत्यनेन प्राप्यते संसार मोचकत्व विश्वाधिकत्वानि नारायणे न उपपद्यते किन्तु सर्वकालं निर्दिशयानन्द बहुकृत्वं तत् परमेश्वर धर्मस्य परमाकाश शब्दित पुरा आकाश इत्यस्य
वायवी सवायु आकाश इन सवायु आकाश इति आनन्दतीर्थीयानां मतं वर्तते। अस्य अस्माकं श्रीकण्ठाचार्यमते तु और अपयदीक्षितमते तु सा अ, शक्तिशबलितत्वात् निजशक्तिशबलितत्वः शबलितत्वात् परमेश्वर निजशक्ति शबलित परमेश्वरस्यैव ईक्षति कर्मादीनां संभवः। परमेश्वरस्यैव एवं विधः कर्मः सिद्ध्यति। परमाकाशशब्दस्य निर्तिशय आनन्दावस्थाविशेषरूपे नारायणे न संभवति इति भावः। इतश्च नारायणो नेक्षित नैक्षति विषयः इत्याह कथञ्च एतद्इति जीवघनात् परादिति पञ्चम्योर् वैयधिकरण्यमेव उक्तम्। जीवघनात् परात् हिरण्यगर्भात् तत्र सर्वत्र पञ्चमी व्यधिकरणे वर्तते। एकस्मिन्नेव अधिकरणे जीवघनं परात्परत्वं हिरण्यगर्भत्वम् इत्यादीनि युक्त्या न सिद्ध्यति। अधिकार्थलाभादिति भावः। ननु तयोरो वैयधिकरणे करण्येऽपि हिरण्यगर्भात् पर ईक्षति कर्मगत परत्वावभूत अधिभूतो नारायण इति कुतो वसीयते येन ईक्षति कर्म नारायणो न स्यात् इत्याशङ्क्याः। तत्र शान्तत्वादीनां और ईक्षति कर्म परत्वादि अवधिभूतो नारायण इति कुतो वसीयते ईक्षति कर्म नारायणो न स्यादिति इति आशंक्य आह नारायण परम। तो तैत्तिरीय दहर विद्यया अणोरणीयान् समनुस्मरेत्य अणोरणीयान् महतो मह्य अत्र ईयसुन् प्रत्ययस्य रहस्यं पुरास्माभिर्विचारितम् इत्यनुवाके यो देवानाम् इति रुद्रो महर्षिः यो देवानां प्रथमो बभूव इति मन्त्रेण शिवस्य हिरण्यगर्भादधिकत्वे तदनन्तरानुवाके नारायणं परं ब्रह्म इति नारायणात् ब्रह्मणः परत्वम् उक्तम्। अच्छा, नारायण परं ब्रह्म इति भवतां मते अस्य विच्छेदः कथं स्यात्? नारायणात् ब्रह्मणः परत्वम् इति वा अर्थः नारायण एव परं ब्रह्म इति विच्छेदे सति नारायण तत्र तु सुप्लोपः न भवितव्यः। नारायणः परं ब्रह्म इति पाठः स्यात्। ऐसा पदार्थ तो निरुत्पलमितिवत् अभेद एव नीलञ्च उत्पलम् कर्मधारयः कर्मधारयः सन्ति। तो एतदेव समीचीनं प्रतिभाति। नारायणात् ब्रह्मणः परत्वम् उक्तं तत् किं नारायणात् परं ब्रह्म इत्याकाङ्क्षायां रगं सत्यम् इति तदनन्तरानुवाक्ये शिव एव नारायणात् परं ब्रह्म इति प्रदर्शितम्। तदनन्तरं नारायण परब्रह्म आत्मा नारायण पर नारायण परज्योति आत्मा नारायण तदनन्तरम् अस्य द्वितीये अनुवाके ऋतं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् अस्मिन् विश्वरूपं विरूपाक्षं विश्वरूपाय वै नमो नमः। अत्र नारायणस्य विश्वरूपत्वं विश्वरूपत्वं नारायणः विश्वरूपः तेन हिरण्यगर्भात् परो नारायणः ततः परः शिवः इति स्पष्टं च एतत् शिवसङ्कल्पोपनिषदि शिवसङ्कल्पोपनिषत् अपरः भवति शिवसङ्कल्पसूक्तम् अन्यं भवति। तो शिवसङ्कल्पोपनिषदि शिवसङ्कल्पसूक्तानाम् अष्टानां मन्त्रः शिवसङ्कल्पसूक्ते कति मन्त्राः सन्ति बॉबीजी? पंच षड् मंत्र पंच वा षड् वा षड्मन्त्राणि तो तेपि सन्ति। तदनन्तरं तस्य विस्तरः शिवसङ्कल्प उपनिषदि परात् परतरं ब्रह्म इति मन्त्रे अधः तदर्थपत्तिविज्ञानादि हिरण्यगर्भात् परो नारायणः एव इति भावः। तस्माद् ह्य ईक्षति विषयो न हिरण्यगर्भो नापि नारायणः किन्तु उदाहृत विद्यायां यदनेकमङ्गलगुणविशिष्टं दिव्याद्भुतरूपं च ब्रह्मवर्णितं तदेव इति तत्रत्य गुणरूपविवरणपूर्वकम् उपसंहरति। तस्मात् का उपसंहरति भाषी श्रीकण्ठभाष्य। अस्य केवलं ये टीका मात्रं वदति व्याख्या प्रतिपदम् एकैकस्य तस्मात्
पुरीधरपुण्डरीकम् इत्यादिकं शारीरादिकरणे विवृत्तं प्रणववर्णव्यत्यासरूपः। तत्र प्रणववर्णव्यत्यासः अत्र ये वर्णव्यत्यासः वर्तते। वर्ण किं वर्णव्यत्ययः व्यत्ययः एक एव भवति, भिन्नं भिन्नं। वर्णव्यत्यासः वर्णव्यत्ययः एव वर्णव्यत्यासः। अयमर्थो लिङ्गपुराणे शिवेनम्बिकायै वर्णितः त्वदीयः प्रणवः कश्चित् मदीयः प्रणवस्तथा तदीयो देवी मन्त्राणां शक्तिभूतो न संशयः। तदीयः प्रणवः उकारम् आदौ अन्यस्य, तदनन्तरं मकारम्, अकारं मकार अनन्तरं अन्यस्य, तत्र आद्य वृद्ध्या उमा इति पदं निष्पद्यते। उमा इति भवति देवी प्रणवः। अत एव प्रोक्तं त्वदीयः प्रणवः मदीयः प्रणवः अकार उकार मकार इति क्रमेण। त्वदीयो देवी मन्त्राणां शक्तिभूतो न संशयः। अकारो उकार मकाराः मदीये प्रणवे स्थिता, उकारं च मकारं च अकारं त क्रमेण तु त्वदीयं प्रणवं विद्धि त्रिमात्रं पुलुतमुत्तमम्। दीर्घप्लुतोदात्त भवति सामवेदीयः प्रणवः। यत् उद्गीत इति पदवाच्यं तद्भवति दीर्घप्लुतोदात्तः। उदात्तानुदात्तस्वरितः भवति ऋग्वेदीयानां यजुर्वेदीयानां। त्रैश्वर्य उदात्तः भवति तस्य ये ऋग्वेदीयाः एव ऋग्वेदीयाः अकारं लिखित्वा तस्य अग्रे 3 इति संख्यां लिखित्वा अग्रे मकारं लिखति। त्वदीयं प्रणवं विद्धि त्रिमात्रं प्लुतमुत्तमं व्यपदिश्यत इति उक्तम्। त्रिमात्रं प्लुतम् उत्तमम् उमा इत्यस्मिन् उकारे अनुदात्तः, मकारे स्वरितः और मकार उत्तरवर्ती अकारे अनुदात्तः। उकारच मकारच अकारं च क्रमेण तु त्वदीयं प्रणवं विद्धि त्रिमात्रं प्लुतमुत्तमं व्यपदिश्यत इति उक्तम्। ननु यः धरविद्योपवर्णितस्य तत्स्थानरूपविशिष्टम् एव ब्रह्मेक्षरकर्मत्वेन व्यपदिश्यत इति कुतः सिद्ध्यते? पुरुषयम् इति विशेषः। ननु स सामभिरुन्नीयते ब्रह्मलोकम् इति तस्मादेव घनादिति ब्रह्मलोकं प्राप्तस्य स इति सर्वनाम्ना परामर्शात् पर्यन्तविद्यादिवर्णित परमाकाशरूप ब्रह्मलोकस्थान तदुचितरूपगुणविशिष्टं ब्रह्मेक्षणीयम् इति कुतो न सिद्ध्यते? भवता अकार उकार मकार इति क्रमेण ब्रह्मा विष्णुः रुद्रः शिवः इति मकार उत्तरवर्ती इति शिव एव भवता यत् निर्णीतं तत्र मूले सामभिरुन्नीयते ब्रह्मलोकम्। लिङ्गभिः भूलोकं यजुर्भिः अन्तरिक्षं सामभिः ब्रह्मलोकम् उन्नीयते। स एतस्मात् युवघनादिब्रह्मलोकं प्राप्तस्य स इति सर्वनाम्ना ब्रह्मेक्षणीयं ब्रह्मणः ईक्षणं ब्रह्मणः उपासना कथं न सिद्ध्यते? कुतो न सिद्ध्यते? वाक्यवैयर्थ्य प्रसंगात् न सिद्ध्यति। तत्र वाच्ये वैयर्थ्यं स्यात्। वैयर्थ्यम् अर्थात् अर्धे वैगुण्यं स्यात्। तल्लोकं प्राप्तस्तं पश्यति इत्यर्थः। मकारेण सामभिरुन्नीयते ब्रह्मलोकं। सामभिः यत्तद् कवय उन्नयन्ति अर्थात सामभिः सामलोकं प्राप्तः ब्रह्मलोकं पश्यति इति सिद्ध्यन् अर्थो हि एतस्मात् इति वाक्यं न अपेक्षते। यदि अनेनैव तल्लोकं प्राप्तः तं पश्यति इति अर्थेन सिद्ध्यन् अर्थो हि स एतस्मात् जीवघनात् परात् परात् इत्यादि वाक्यं तत्र न अपेक्षन्ते। ततेषाम् आवश्यकता एव नास्ति विरुक्तिदोषस्य। कथं तर्हि तद वैयर्थ्यम्? अर्थात् वैयर्थ्यम् एव। परं पुरुषम् अभिध्यायेत इत्येतदनन्तरं तद्योजनम्। तथा सति ध्यानस्य परब्रह्मलोकप्रापकत्वे द्वारतया तत्साक्षात्कारः
प्रदर्शितो भवति। ध्यानस्य साम्नां ध्यानस्य ध्यानद्वारा भूतसाक्षात्कारस्य आप्रायणात् तत्रापि हि दृष्टम् इत्यधिकरणभाष्ये दर्शितः हृदपुण्डलीक एव भवति पुरुषयम् इति विशेषणं युज्यते अपि युज्यते तस्मात् पाठक्रमात् अर्थक्रमस्य बलीयत्वात् एतस्मात् वाक्यस्य प्रागेव अन्वयम् अभिप्रेत्य दहरविद्योपवर्णित विशेषणानाम् इच्छति कर्मणि संयोजनं युक्तमेव अथ ब्रह्मलोकशब्दोक्ते शिवपदे तद्विष्णोरिति मंत्रार्थ प्रत्यभिज्ञाया अविरोधम् उपपादयति यदुक्तम् इत्यादि। तद्विष्णोरिति मंत्रस्य शिवपदविषयत्वम् एव वक्तुं युक्तं न तु शिवविषयत्वम्। तद्विष्णोः परमं पदं शिवयोः शिवस्य विष्णुना ऐक्ये सति विष्णोर्यत्पदं तत् शिवस्यापि पदं भवति। ये ननु अर्थात् ये अनेन अत्र शंका क्रियते अविरोधार्थं तद्विष्णो इति मंत्रस्य शिवपदविषयत्वं वक्तुं युक्तं न तु शिवविषये तद्विष्णोः इत्यस्य विष्णोः पदम् इति उक्तं तत् विष्णुविषयं नास्ति। तथैव शिवपदम् इति उक्ते सति यदि शिवः शिव एव विष्णुः तर्हि शिवस्य तत् शिवपदम् इति वक्तुं युक्तं न तु शिवः तस्य शिवविषयत्वोपपादनम् अपि दुष्करम्। न हि प्रपञ्चाकारेण अवस्थितस्य विष्णोः शिवपदं स्वरूपं किन्तु शिवशक्तिरूपः परमानन्दः। अत्र एवम् अवधार्यते एभ्यः एकान्ततः विष्णोः ये किं नाम येषां मतं श्रीवैष्णवादि मतम् असहमानाः ते कैवल्याद्वैतिनः भवन्ति। तेषां कश्चित् भ्रमः इदानीमपि वर्तते। तेषां मते यदा तद्दिनं कः आसीत् ये घण्टाकर्णाचार्यः तो घण्टाकर्णाचार्य प्रभृतयः भवन्ति ते विष्णोः वार्ताम् अपि न स्वीकुर्वन्ति। तेभ्यः एव शिवपदत्वोपपादनं तु सुकरं। तद्विष्णोः परमं पदं प्रपञ्चावच्छिन्नं भवति। विष्णुः प्रपञ्चानवच्छिन्नः भवति अनवच्छिन्नं भवति शिव। प्रपञ्च विष्णु तद्विष्णोः अर्थगत्या विष्णोर्व्यापकत्वात् विषयव्यापने इति अर्थात् परमं रूपं यः परमानन्दः परमाकाशरूपः शिवपदतयापि वर्तते इति। एवमेव सोध्वनः पारमाप्नोति तद्विष्णो परमं पदम् इति कठवल्ली मंत्रस्य ये अध्वना परमाप्नोति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः अस्मिन् मंत्रे यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः इति कठवल्ली मंत्रस्य शिवपदविषयत्वोपपादनं कृतं कार्यं बादर्यस्य दक्षिपपत्तिः यस्य इत्यधिकरणे इति चेत् साग्रे वक्षति चतुर्थे सर्वान्ते कार्यं बादरीरस्य दत्त्युपपत्तेः इहापि एवाभिप्रायः तदेव शिवाविधं ब्रह्म इत्यादि तु शिवशक्त्योरभेदोपचारेण प्रवृत्तम् इति न दोषः। शिवस्त्वं शक्तिस्त्वं त्वमसि समया त्वं समयिनी त्वमात्मा त्वं दीक्षा त्वमय मणिमादिगुणगण अविद्या त्वं विद्या त्वमसि निखिलम् किं पृथक्तत्वं तत्त्वो भगवति न वीक्षामः। तदैव शिवाविधं ब्रह्म इत्यादि तु शिवशक्त्योरभेद उपचारेण प्रवृत्तम् इति न दोषः। दर्शितो हि प्रागानन्दो ब्रह्म इत्यादि श्रुतिषु आनन्दमयो अभ्यासात् तत्र आनन्दमयोऽभ्यासात् इत्यत्र आकाशस्थल्लिङ्गात् इत्यादि सूत्रेषु शिवशक्त्योरभेदोपचारः। क्वचित् येषां हरिहरात्मकम् अपि भाष्यं भवति तत्र यदा पूर्वं प्रोक्तं विष्णोः या चिदंबरगता या शक्तिः तया शबलितः विष्णुरेव परब्रह्म परमेश्वरः इति यदुक्तं तत्र केषाञ्चित् मते प्रपञ्चावच्छिन्नः विष्णुर्भवति। एक अथर्वशीर्षे अपि वर्तते यः विष्णु यावा देवी तस्मै तस्यै नमो नमः।
तो यदो विष्णुशिवयोरुपादाननिमित्तयोरवस्थाभेदमन्तरेण स्वरूपभेदो नास्ति इति ईक्षति कर्माधिकरणम् आकाशस्थल्लिङ्गात् इत्यादि सूत्रे च शिवशक्त्योरभेदोपचारः। अग्रिमम् अस्य विषये मतान्तरेण भगवत्पादमते श्रीकण्ठमते रामानुजमते आनन्दतीर्थमते अस्य अर्थः कथं भवति इति किञ्चित् संक्षेपेण विचार्य तदनन्तरं दहराधिकरणम् आरभिष्यामः। पठ्यतां पंडित जी। पंचशतिक नाम ग्रन्थः वर्तते। पंचशती नाम न जाने कस्मिन् कस्य सम्प्रदायस्य। पुरा पंचशतिका परिमल इति तु गोरक्षसम्प्रदायस्य ग्रन्थः वर्तते। पंचशतिके तु भद्रकाली नाम्ना अस्याः स्मरणम् अस्याः कालकर्षिण्याः यद्वा अत्र दिव्याः या कला रुद्रकाली इव भद्रकाली इति पदेन निर्दिश्यते। नामभेदेऽपि वस्तुनि न कश्चित् भेदः तत्र सन्ति पर्यायाः। यथोक्तं गमा गमसो सुगम्यस्तां महाबोधावलोकिनी मायामलविनिर्मुक्ता विज्ञानामृतनन्दिनी सर्वलोकस्य कल्याणी रुद्रा रुद्रसुखाप्रदा यत्रैव शाम्यति कला रुद्रकाली सा स्मृता भेदस्य द्रावणात् भद्रा भद्रकाली भेदस्य द्रावणात् भद्रा। भद्र इति भकारेण भेदः और द्राकारेण द्रावणं भद्रा सिद्धिः तरीति स्यात्। अथ इदानीं प्रमेय जगति भ्रम्यमाणा। पुरा एकवारम् आगच्छति प्रमेय जगति भ्रमति या कला प्रमेय जगति भ्रमति जगति मुत्पाद्य प्रमेये या भ्रममाणा व्याप्नुवती इति अर्थः समीचीनः। तत्र भ्रमति अहमेव वात इव प्रवामि आरभमाना भुवनानि विश्वा। आत्मसूक्ते भगवती प्रवीति अहमेव वात इव प्रवामि आरभमाना भुवनानि विश्वा भुवनानि विश्वा। तत्र भगवत्याः केनापि अपि स्वैरेण स्वातन्त्र्येण वर्ष्मणा द्यामुदे मां वर्ष्मणा उपस्पृशामि अहमेवातैव प्रवामि आरभमाणा भुवनानि मया स्वर्णमतियो पश्यति यः प्राणित्ययीं शृणोति तम्। अनेन भगवत्या सर्वाधारत्वमपि आत्मनः ख्यापितम् और आत्मनः सर्वनियामकत्वं प्रशासितृत्वम् अपि अनेनैव सूचितम्। तो प्रमेय जगति भ्रममाणा तत्र उन्मत्त प्रमत्तादिवद भ्रममाणा भगवती नास्ति किन्तु व्याप्यमाना। सृष्टिवैचित्यम् आरचयति या अस्याः शक्तिः यदा कलन स्वभाव वैचित्र्यं निश्चिनुते तदैव क्रियात्मिका कुटिला भृगुटिया निरीक्ष्य तां सृष्टिचित्रतां विलोकयति। एकया कलया सा सृष्टिं विरचयति माया द्वितीयया मेय जगति प्रमेयं व्याप्नुवति तस्मिन् भ्रमति और तदनन्तरं कुटिलया अर्थात संजिहीर्षया सा तान् आत्मसात् करोति। अद्य कः श्लोकः वर्तते भवि भट्टजी? भवि जी पंचविंशतितमः चतुर्विंशतितमः। भट्टजी अपगतः किम्? अच्छा निर्गतः नेट् नास्ति।
भ्रू फटिजी निर्गत कस्यचित् नीरज भरद्वाज महाभागस्य पुरतः ग्रन्थः वर्तते किम्? समीचीनं ग्रन्थः वर्तते नास्ति वर्तते समीचीनं चिदगनचन्द्रिका। अच्छा, 39तमः श्लोकः पठ्यते। उन्मिषन् निमिषदर्कबिम्बया हम उद्घाटे आदि संत उद्घाट्यते। लोग तो ये क्या बतते हैं बिल्कुल ये श्लोक संख्या 39 द्विशताधिक 39 तमः श्लोक। ये कल्प पठ्यताम्। उन्मिषन् निमिषदर्कबिम्बया उन्मिषन् निमिषन्दर्कविम्बया अनन्तयाम्ब परमार्थमध्यतः नन्तयाम्ब परमार्थमतः अग्निमूर्तिरिह सृज्यते त्वया अग्निमूर्तिरिह सृज्यते त्वया भक्ष्यतेऽपि च सकृत् प्रभातया। भक्ष्यते अपि च सकृत् प्रभातया उन्मिषन् निमिषदर्कबिम्बया अर्कबिम्बया अर्कबिम्बः भवति चित्चन्द्रः चित्सूर्यः। चित्सूर्यस्य निमेष उन्मेष रूपेण तस्य बिम्बरूपेण अनन्तया परमार्थमध्यतः अग्निमूर्तिः सृज्यते। लौकिके सूर्ये तस्य अभ्यन्तरे अग्निर्भवति। एवं अर्कबिम्बया अर्कबिम्बया अर्क सूर्य रश्मिभिः सूर्येण चित्सूर्येण चिदग्निः सृज्यते। भक्ष्यते इति च सकृत् प्रभातः। तदनन्तरं सकृत् प्रभातः सकृत् दिवा यत् भवति सकृत् दिवा भवति। अस्य वेदारण्यके आत्मज्ञस्य यः एवं जानाति आत्मनः तस्य कदानीमपि रात्रिर्न भवति। तत्र नित्यं दृशि स्वरूपं दृक्स्वरूपम् आत्मनः यः जानाति न दृशुर्दृशेर्विपरिलोपो विद्यते अपरिणामित्वात्। तो अस्य दृशोः दृशेः अविपरिलोप एव सकृत्वा एकवारं मुदिते सति तदनन्तरं पुनः कदानीमपि तस्य स नैव अस्तं गच्छति। अतएव सकृत् प्रभातया त्वया अग्निमूर्तिः सृज्यते अग्निमूर्तिः भक्ष्यतेऽपि अर्थात आत्मसात् अपि क्रियते। तो चित् सूर्य रूपेण अवस्थितया त्वया वह्निः अर्थात अग्निः चिदग्निः उत्पाद्यते और चिदग्निः त्वया आत्मसात् अपि क्रियते। तदुक्तं येन रश्मिप्रवाहो निमेषोन्मेषौ भजत इति चेताः परमार्थमध्यतः। परमार्थ अवलग्नतया सूर्योऽपि प्रकाशते। न तत्र ये अनुकृतेः तस्य भाषा तस्य
भासा सर्वमिदं विभाति तत्र सूर्यमण्डलान्तर्वर्तिन्या वह्निमण्डलं सृष्ट्वा तदनन्तरं वह्निमण्डलम् अपि आत्मसात् सूर्यमण्डलम् अर्थात् वह्निमण्डले चित् सूर्यः चिदग्नौ चित् सूर्यः स्वस्मिन् प्रविलाप्य पुनः तत्र सकृत्प्रभातया अग्निमुद्दिश्य नित्यरूपया सापि अग्निमूर्तिर्भक्ष्यत अपि ये समुच्चयार्थ परमार्थतश्चिदानन्द घनीभूता भूतया त्वया अर्कः संकोचविशासशीलः समुत्पन्नः अर्घे संकोचविशासशीलः रश्मीनां प्रसारः और व्यूह इत्यनेन संकोचविशालः विकासः भवति तेन समुत्पन्नः ततः अग्निः तस्यापि पुनस्त्वयैव लयः जायते इति क्रमेण भगवत्या एव चित्सूर्यस्य चिदग्नेः आविर्भावः भवति इति अस्मिन् श्लोके प्रतिपादितम्। अथ इदानीं सूर्यरश्मयोऽपि शक्तिं शरणीकृत्यैव सुखमासत इति तथ्यं शक्तिप्रशंसामुखेन वर्णयति। अत्र भवति वरमार्गकात् भर्गनाम्न इह भारवेः शिखा भर्गनाम्ना इह भारवेः शिखा शक्तिरम्ब विषयेन्धनोन्मुखी तिरम्बविषयेन धनोन्मुखी शान्तिधामजुषि याति निर्वृतिम् शान्तिधामयुति याति निर्वृतिम् त्वय्यसौ खलु शिवैकपावके त्वय्यसौ खलु शिवैकपावके शिवैकपावके शिवपावके यत्र सम्बुध्यन्तं वर्तते यदि सप्तमन्तं यदि सप्तमन्तं तर्हि कालाग्निरुद्रस्य अग्निभूतः महासंवर्तकाग्निरूपिण्या हे भगवती त्वय्येव सर्वं निर्वृतिं याति त्वयि शान्तधामञ्जुषि निर्वृतिं याति तस्तमेति। तो भर्गनाम्न इह भारवेः शिखा भारवीः भा सूर्यः सूर्यरश्मयः शक्तिरम्ब विषयेन्धनोन्मुखी विषयरूप इंधने या विषयानि तत्र तत्र इधमकाष्ठरूपिणी रूपी विषयेषु इधमकाशरूपेषु विषयेषु भारवेः शिखा शान्तिधामे निर्वृतिं याति यथा इधमकाष्ठं सन्दह्य वह्निः स्वयोनौ उपशाम्यते एवमेव विषयेन्धनं तत्र कलया मेयेन्धनं पृष्यति इति प्रतिविज्ञानदयकारः। शक्तिः विषयेन्धनोन्मुखी तव शक्तिः शक्तिरूपिणी भवति वा शान्तिधामं धामजुषि निर्वृतिं याति त्वय्यसौ खलु शिवैकपावके शिवैकपावके शिवाग्नौ अर्थात चिदग्नौ त्वय्येव ये विषयोन्मुखी शक्ति विषयेन्धनं पुरुष्य दग्ध्वा भर्गनाम्नि तव शिखा त्वय्येव अस्तम्। ये आगमिकं रहस्यं तत्र ये ध्यानादिकं कुर्वन्ति तेभ्यः अंतर्यागे निरताः तेभ्यः ये एवं अनुभूयते। अत्र महाकविना केवलं प्रतिपादितं वे यद्यपि विश्वानि देव सवितर्दुरितानि परासुवत् यदवदरन्दन्नासुव शन्नो मित्रः आदित्यो ब्रह्मित्यादेशः यश्चयास्मिन्नादित्ये तेजोमयोर्द्वय पुरुष इत्यादि श्रुतिवचांसि सूर्यस्य जगत्सवित्रकल्याणकारित्व ब्रह्मरूपत्तेजोमयत्व इत्यादिकं प्रतिपादयन्ति। तथापि अत्र प्रकाशरूपत्वेनैव तं संस्मृत्य तस्य शक्तिरपि विमर्श शक्तिप्राप्त्यैव आनन्दपर्यवसितिः प्रतिष्ठापिता। ये स्वयं सूर्यः स्वभासा न तपति किन्तु भगवत्या एव सन्निधानेन किं भवति सन्निधानेन स्फूर्तिं सत्तां च प्राप्य जगतः प्रकाशकत्वं बाह्य सूर्यस्य भवति और नादात्मनः अभ्यन्तर अंतर सूर्यस्य चित् सूर्यस्य भी एवमेव प्रकाशकत्वं भवति। विवर्षाख्या चित् स्वातन्त्र्यमयो शक्तिः शिवमयी पुनाति शक्ति सहकारेण आत्मानं पावयित्वा शिवो अन्ते शक्तावेव हृदय रूपायां चिराय शांति प्लवति। अतएव प्रकाश
रविरपि विषयोन्मुख एव अर्थात प्रकाश रविः विषयोन्मुखः सन्नपि शक्तिसहचारेण तत्र विषयेन्धनं दग्ध्वा अत्र केवलं तु मायया मेयेन्धनं मात्रया मेयेन्धनं पृष्यति इति आरोहावरोहेण मायाधस्तनीयानां मेयानां पुनः उन्मेषप्रसङ्गात् तत्र भूयः स्यात् प्रतिमीलनम् इत्यनेन तस्य भावी उन्मीलनविपेक्षया तत्र सम्पूर्णं मेयेन्धनं न पृष्यति किन्तु मात्रया ये किञ्चित् तत्र सावशेषं मेयेन्धनं पृष्यति केवलं प्रकाश रविरपि विषयोन्मुखा एव शक्तिसंहारेण तस्चिदानन्दलाभ इति पत्यात् अत इदानीं प्राणिनोऽन्तर्हृदि स्फुरदर्थपञ्चकम् एव स्वातन्त्र्यात् बहिःसृज्यत इति स्तुतिमुखेन प्राह यो मृताण्डनिवमर्थपञ्चकम् यो मृताण्डनि भरमर्थपञ्चकम् प्राणिनः स्फुरति भामयो रविः प्राणिनः स्फुरति भामयो रविः संहृतार्थमनुअन्तराहितम् घृतार्धमनुम् अन्तराहितम् तद्बहिःसृजति चार्थपञ्चकम् तद्बहिः सृजति चार्थपञ्चकम् अर्थपञ्चकं पृथिव्यादिपञ्चमहाभूतानि प्राणिनः यः भामयो रश्मिवान् सूर्यः आभाति अमृताण्डनिभमर्थपञ्चकम् अर्थ अमृताण्डनिभम् अमृतं यद्विना तत्र विवेक व विरूपाक्षः भवति विरूपाक्षपञ्चाशिकायाम् अस्माभिरधीतं यं विना मृतम् अंडवत् भवति और येन अधिष्ठिताः स मार्तण्डः यस्मात् मृतम् अंडवत् सूर्यः भवति यं विना स भवति मार्तण्डः और येन अधिष्ठितः स एव मार्तण्डः सप्रकाशात्मना शिवेन तस्य विमर्शशक्तिभिः अधिष्ठितः भवति मार्तण्डः और यदि निर्गतः तर्हि किम् अवशिष्यते मृतम् अंडं जडलोष्ठवत् संपूर्णं ब्रह्मजातं भविष्यति यदि शक्तिना शिवेन वा अधिष्ठितं न स्यात्। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने।